देवेभ्यो देवेभ्य इति ब्रूतादिति देवेभ्यः देवेभ्यो देवेभ्य इति देवेभ्य एवैव देवेभ्य इति देवेभ्य एव देवेभ्य एवैव देवेभ्यो देवेभ्य एवैनमेनमेव देवेभ्यो देवेभ्य एवैनमो नमावेदयति वेदयत्येनमे नमावेदयति वेदयत्यन्मनवेदयत्यावेदयत्यन्मनवेदयति वेदयत्यन्मेनमे नमनवेदयति वेदयत्यन्मे नमो नमन्मेनं देवा देवाय नमन्मेनं देवा देवा देवायेनमेनं देवा बुध्यन्ते बुध्यन्ते देवायेनमेनं देवा बुध्यन्ते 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 देवा देवा बुध्यन्ते शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति राजराजेश्वरानुग्रह प्रसाद सिद्धिरस्तु మనకి